കേരളത്തിലെമ്പാടുമുള്ള ഓഡിയോ വീഡിയോ CD ഉപഭോക്താക്കൾക്ക് ഒരു സന്തോഷ വാർത്ത. ഓഡിയോ സിഡികളുടെയും വീഡിയോ സിഡികളുടെയും വിപുല ശേഖരവുമായി horizon audio and video super മാർക്കറ്റിന്റെ പുതിയ ഹോൾസെയിൽ ഷോറൂം MG റോഡിൽ തുറന്നു പ്രവർത്തനം ആരംഭിച്ചിരിക്കുന്നു. എല്ലാ പ്രമുഖ കമ്പനികളുടെയും മലയാളം, തമിഴ്, ഹിന്ദി, ഇംഗ്ലീഷ് സിനിമകൾ, ആനിമേഷൻ ഫിലിമുകൾ, കവിതാ സമാഹാരങ്ങൾ, സൂപ്പർ ഹിറ്റ് ഹാസ്യ പരിപാടികൾ, ബ്ലാങ്ക് സിഡികൾ, ഡിവിഡികൾ, ഇതുമായി ബന്ധപ്പെട്ട അനുബന്ധ സമാഹാരങ്ങൾ എല്ലാം ഒരേ കുടക്കീഴിൽ. Horizon audio and video super market. പഴയതും പുതിയതുമായ വിവിധ ഭാഷകളിലുള്ള സിനിമകളുടെയും ഗാനങ്ങളുടെയും സീഡികൾ ഹൊറിസോണിൽ നിന്നും യഥേഷ്ടം തിരഞ്ഞെടുക്കാം. എല്ലാ കമ്പനികളുടെയും DVD, audio CD, video CD, MP3, computer games, CD player, home theatre എന്നിവ പർച്ചേസ് ചെയ്യുമ്പോൾ മറ്റാർക്കും നൽകാനാവാത്ത വിധം 10% വരെ ഡിസ്കൗണ്ട് നൽകുന്നു. Horizon audio and video super market. നിങ്ങൾ എവിടെ തേടി നടന്നാലും ലഭ്യമാവാത്ത സിനിമകളുടെയും ഗാനങ്ങളുടെയും അത്യപൂർവ ശേഖരം എറണാകുളം MG റോഡിലെ horizon audio and video super മാർക്കറ്റിൽ മാത്രം. കൂടുതൽ വിവരങ്ങൾക്ക് ഹെൽപ്പ് ലൈൻ നമ്പറുമായി ബന്ധപ്പെടുക: 04844021473. Horizon audio and video super market, Safa complex, TD east Sannidhi, beside metro Mafatlal, MG road, Ernakulam, Cochin 35. Phone 04844021473. ഗ്രഹസൂക്തം നവഗ്രഹമന്ത്രാക്ഷരി. ഈ കലിയുഗത്തിൽ മനുഷ്യരിൽ നവഗ്രഹങ്ങൾക്കുള്ള സ്വാധീനവും ഗ്രഹ പീഡ പരിഹാര മന്ത്രങ്ങളുമാണ് ഗ്രഹസൂക്തം നവഗ്രഹമന്ത്രാക്ഷരി. നമസ്കാരം. ഓം രാഹവേ നമഃ. രാഹു എന്ന ഗ്രഹം മനുഷ്യജനങ്ങൾക്ക് കൂടുതൽ ദോഷഫലങ്ങളെ ചെയ്യുന്ന ഒരു ഗ്രഹമായിട്ടാണ് കാണുന്നത്. ഈ ദോഷഫലങ്ങൾക്ക് കൂടുതലായി പരിഹാരങ്ങൾ നടത്തുക സർപ്പാരാധന കേന്ദ്രങ്ങളിലാണ്. കേരളത്തിലെ സർപ്പാരാധനാ കേന്ദ്രങ്ങളായ വെട്ടിക്കോട്, മണ്ണാറശാല, ആമേടമന, പാമ്പുമേക്കാട് എന്നീ ക്ഷേത്രങ്ങൾ ദർശിക്കുകയും യഥാശക്തി വഴിപാടുകൾ നടത്തുകയും ഇതിൽ പറഞ്ഞിരിക്കുന്ന സ്തോത്രങ്ങൾ കൃത്യതയോടെ ശ്രവിക്കുകയും ജപിക്കുകയും ചെയ്യുക വഴി രാഹുർദോഷ പരിഹാരം നൽകി എല്ലാവിധ അഷ്ടൈശ്വര്യങ്ങളും സിദ്ധിക്കുമാറാകട്ടെ എന്ന് പ്രാർത്ഥിച്ചുകൊണ്ട് നന്ദി, നമസ്കാരം. शुक्लाम्बरधरं विष्णुं। शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजा आनन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानां एकदन्तमुपास्महे एकदन्तमुपास्महे। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिसुधा गात्रः सुदाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्रणवश्च महाद्युतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीर्षो महावक्त्रो दीर्घदंशो महाबलः आतनुश्चोद्वकेशश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपी जगतां पीडां हरतु मे तमः। शिरोरूपाय विद्महे अमृतेशाय धीमहि तन्नो राहुः प्रचोदयात्। ॐ शिरोरूपाय विद्महे अमृतेशाय धीमहि तन्नो राहुः प्रचोदयात्। ॐ शिरोरूपाय विद्महे अमृतेशाय धीमहि तन्नो राहुः प्रचोदयात्। अस्य श्री राहुकवचस्तोत्र महामन्त्रस्य चन्द्र ऋषिः अनुष्टुप् छन्दः राहुर्देवता नीबीजं ह्रीं शक्तिः कं कीलकं मम राहुग्रह प्रसाद सिद्ध्यर्थे जपे विनियोगः। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे मेऽर्धशरीरवान् नासिकां मे कराळास्यः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कण्ठनाशनः भुजङ्गेशो भुजौ पातु नीलमाल्यकरौ मम। पातु वृक्षस्तपोमूर्तिः पातु नाभिं विधुं तुदः। कटिं मे विकटः पातु ऊरु मे सुरपूजितः। स्वर्भानुर्जानुनी पातु जङ्घे मे पातु चाप्यहः। गुल्फौ गृहाधिपः पातु नीलचन्दनभूषितः। पादौ नीलाम्बरः पातु सर्वाङ्गं सिंहिकासुतः। ॐ राहवे नमः। ॐ सिंहिकेया नमः। ॐ विधुन्तुदाय नमः। ॐ सुरत्रवे नमः। ॐ तमसे नमः। ॐ प्रणये नमः। ॐ गार्ग्याननाय नमः। ॐ सुरागवे नमः। ॐ नीलजीमूतसङ्काशाय नमः। ॐ चतुर्भुजाय नमः। ॐ खड्गखेटकधारिणे नमः। ॐ वरदायकहस्ताय नमः। ॐ शूलायुधाय नमः। ॐ मेघवर्णाय नमः। ॐ कृष्णध्वजपताकवते नमः। ॐ दक्षिणाभिमुखरथाय नमः। ॐ तीक्ष्णदंष्ट्रकराय नमः। ॐ शूर्पाकारासनस्थाय नमः। ॐ गोमेधाभरणप्रियाय नमः। ॐ मूषप्रियाय नमः। ॐ काश्यपऋषिनन्दनाय नमः। ॐ भुजगेशवराय नमः। ॐ उल्कापातयित्रे नमः। ॐ शूलनिधिपाय नमः। ॐ कृष्णसर्पराजे नमः। ॐ वृषत्पालाव्रतास्याय नमः। ॐ अर्धशरीराय नमः। ॐ जाड्यप्रदाय नमः। ॐ रवीन्दुभीकराय नमः। ॐ छायास्वरूपिणे नमः। ॐ कठिनाङ्गकाय नमः। ॐ द्विषचक्रभेदकाय नमः। ॐ कराळास्याय नमः। ॐ भयङ्कराय नमः। ॐ क्रूरकर्मणे नमः। ॐ तमोरूपाय नमः। ॐ श्यामात्मने नमः। ॐ नीललोहिताय नमः। ॐ किरीटिने नमः। ॐ नीलवसनाय नमः। ॐ शनिसामन्तवर्त्मगाय नमः। ॐ चण्डालवर्णाय नमः। ॐ आत्मक्ष्यभवाय नमः। ॐ मेषभावाय नमः। ॐ शनिवत्फलदाय नमः। ॐ शूलाय नमः। ॐ अपसव्यगतये नमः। ॐ उपरागकराय नमः। ॐ सूर्येन्दुच्छविव्रातकारकाय नमः। ॐ नीलपुष्पविहाराय नमः। ॐ ग्रहश्रेष्ठाय नमः। ॐ अष्टमग्रहाय नमः। ॐ कबन्धमात्रदेहाय नमः। ॐ यातुदानकुलोद्भवाय नमः। ॐ गोविन्दवरपुत्राय नमः। ॐ देवजातिप्रविष्टकाय नमः। ॐ क्रूसाय नमः। ॐ घोराय नमः। ॐ शनिर्मित्राय नमः। ॐ शुक्रमित्राय नमः। ॐ अगोचराय नमः। ॐ मौनवे नमः। ॐ गङ्गास्नानयात्राय नमः। ॐ स्वगृहे भूबलाढ्यकाय नमः। ॐ स्वगृहे अस्य बलहृते नमः। ॐ मातामहकारकाय नमः। ॐ चन्द्रायुतचण्डालजन्मसूचकाय नमः। ॐ सूयकाय नमः। ॐ जन्मसिंहाय नमः। ॐ राज्यदात्रे नमः। ॐ महाकायाय नमः। ॐ जन्मकर्त्रे नमः। ॐ राज्यकर्त्रे नमः। ॐ मत्तकाज्ञानप्रदायिने नमः। ॐ जन्मकन्या राज्यदायकाय नमः। ॐ जन्महानिदाय नमः। ॐ नवमे पितृरोगाय नमः। ॐ पञ्चमे शोकनायकाय नमः। ॐ द्यूने कळत्रहन्त्रे नमः। ॐ सप्तमे कलहप्रदायकाय नमः। ॐ षष्ठे वित्तधात्रे नमः। ॐ चतुर्थे वरदायकाय नमः। ॐ नवमे पापधात्रे नमः। ॐ दशमे शोकदायकाय नमः। ॐ अदौ यशप्रदात्रे नमः। ॐ अन्त्यवैर्यप्रदायकाय नमः। ॐ कलात्मने नमः। ॐ गोचराचराय नमः। ॐ धनेककुत्प्रदायकाय नमः। ॐ पञ्चमे दृषणाशृङ्गदायकाय नमः। ॐ स्वर्भानवे नमः। ॐ बलिने नमः। ॐ महासौख्यप्रदायकाय नमः। ॐ चन्द्रवैरिणे नमः। ॐ शाश्वताय नमः। ॐ सूर्यशत्रवे नमः। ॐ पापग्रहाय नमः। ॐ शाम्भवाय नमः। ॐ पूजकाय नमः। ॐ पाठिनपूर्णदाय नमः। ॐ पैठीनसकुलोद्भवाय नमः। ॐ भक्तरक्षाय नमः। ॐ राहुमूर्तये नमः। ॐ सर्वाभीष्टफलप्रदाय नमः। ॐ दीर्घाय नमः। ॐ कृष्णाय नमः। ॐ असितवर्णाय नमः। ॐ विष्णुनेत्रारये नमः। ॐ देवाय नमः। ॐ दानवाय नमः। अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। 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 अर्धकायं महावीरं चन्द्रादित्यविमर्दनं सिंहिका गर्भसम्भूतं तं राहुं प्रणमाम्यहम्। अर्धकायं महावीरं चन्द्रादित्यविवर्धनं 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 सिंहिकागर्भसम्भूतं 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 तं राहुं प्रणमाम्यहम्। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुः शुक्रः शनिभ्यश्च राहवे केतवे मङ्गलम्। मङ्गलं शुभमङ्गलम् मङ्गलं जयमङ्गलम् मङ्गलं नित्यमङ्गलम्। ഗ്രഹസൂക്തം നവഗ്രഹ മന്ത്രാക്ഷരി. ഈ കലിയുഗത്തിൽ മനുഷ്യരിൽ നവഗ്രഹങ്ങൾക്കുള്ള സ്വാധീനവും ഗ്രഹ പീഡപരിഹാര മന്ത്രങ്ങളുമാണ് ഗ്രഹസൂക്തം നവഗ്രഹ മന്ത്രാക്ഷരി. നമസ്കാരം. ഓം കേതവേ നമഃ. കേതു എന്ന ഗ്രഹം കൂടുതലായി ദോഷഫലങ്ങളെ ഉണ്ടാക്കുന്ന ഒരു ഗ്രഹം. ഈ ഗ്രഹത്തിൻ്റെ ദോഷഫലങ്ങൾ ദൂരീകരിക്കുന്നതിന് വേണ്ടി നവഗ്രഹ പ്രതിഷ്ഠയുള്ള ക്ഷേത്രങ്ങൾ ദർശിക്കുകയും കേതു എന്ന ഗ്രഹത്തെ പ്രീതിപ്പെടുത്തുന്നതിന് വേണ്ടി കേതുർഗ്രഹ പൂജയും മുതിര എന്ന ധാന്യം കേതുർഗ്രഹത്തിൽ സമർപ്പിക്കുകയും അഭിഷേകം നടത്തുകയും നവഗ്രഹ പൂജയും നടത്തിയ കേതു എന്ന ഗ്രഹത്തെ കൊണ്ട് ഉണ്ടാകുന്നതായ എല്ലാവിധ ദോഷങ്ങളെയും ദൂരീകരിച്ച് ആയുസ്സും സമ്പത്തും സമൃദ്ധിയും ഉണ്ടാകും എന്നാണ് ആചാര്യവചനം. ഓ കേതവേ നമഃ. നമസ്കാരം. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अगजा आननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे एकदन्तमुपास्महे। ग्रहाणामादिरादित्यो लोकरक्षणकारकः विषमस्थानसम्भूतां पीडां हरतु मे रविः। रोहिणीशः सुधामूर्तिसुधा गात्रः सुधाशनः विषमस्थानसम्भूतां पीडां हरतु मे विदुः। भूमिपुत्रो महातेजा जगतां भयकृत् सदा वृष्टिकृद्वृष्टिहर्ता च पीडां हरतु मे कुजः। उत्पातरूपी जगतां चन्द्रपुत्रो महाद्युतिः सूर्यप्रियकरो विद्वान् पीडां हरतु मे बुधः। देवमन्त्री विशालाक्षः सदा लोकहिते रतः अनेकशिष्यसम्पूर्णः पीडां हरतु मे गुरुः। दैत्यमन्त्री गुरुस्तेषां प्रणवश्च महाद्युतिः प्रभुस्ताराग्रहाणां च पीडां हरतु मे भृगुः। सूर्यपुत्रो दीर्घदेहो विशालाक्षः शिवप्रियः दीर्घचारः प्रसन्नात्मा पीडां हरतु मे शनिः। महाशीर्षो महावक्त्रो दीर्घदंष्ट्रो महाबलः आतनुश्चोर्ध्वकेशश्च पीडां हरतु मे शिखिः। अनेकरूपवर्णैश्च शतशोतसहस्रशः उत्पातरूपी जगतां पीडां हरतु मे तमः। पद्मपुत्राय विद्महे अमृतेशाय धीमहि तन्नो केतुः प्रचोदयात्। पद्मपुत्राय विद्महे अमृतेशाय धीमहि तन्नो केतुः प्रचोदयात्। पद्मपुत्राय विद्महे अमृतेशाय धीमहि तन्नो केतुः प्रचोदयात्। अस्य श्रीकेतुकवचस्तोत्रमहामन्त्रस्य पुरन्दर ऋषिः, अनुष्टुप् छन्दः, केतुर्देवता, मम केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। चित्रवर्णः शिरः पातु फालं मे धूम्रवर्णकः, पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः, घ्राणं पातु सुवर्णाभः द्विभुजं सिंहिकासुतः, पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः, बाहू पातु सुरश्रेष्ठः कुक्षिं पातु महोरगः, सिंहासनं कटिं पातु मध्यं पातु महासुरः, ऊरू पातु महाशीर्षो जानुनी च प्रकोपनः, पातु पादौ च मे रौद्रः सर्वागं रविमर्दकः, य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वदुःखविनाशः स्यात् सत्यमेतन्न संशयः। ॐ केतवे नमः। ॐ स्थूलशिरसे नमः। ॐ शिरोमात्राय नमः। ॐ ध्वजाकृतये नमः। ॐ नवग्रहयुताय नमः। ॐ सिंहिकासुरीगर्भसम्भवाय नमः। ॐ महाभीतिहराय नमः। ॐ चित्रवर्णाय नमः। ॐ श्रीपिङ्गलाक्षाय नमः। ॐ फलधूम्रसङ्काशाय नमः। ॐ तीक्ष्णदंष्ट्राय नमः। ॐ महोरगाय नमः। ॐ रक्तनेत्राय नमः। ॐ चित्रकारणे नमः। ॐ तीव्रकोपाय नमः। ॐ महाशूराय नमः। ॐ पापकण्टकाय नमः। ॐ क्रोधनिधये नमः। ॐ छायाग्रहविशेषकाय नमः। ॐ अन्त्यग्रहाय नमः। ॐ महाशीर्षाय नमः। ॐ सूर्यारये नमः। ॐ पुष्पवद्गृहिणे नमः। ॐ वरदहस्ताय नमः। ॐ गदापाणये नमः। ॐ चितशुभ्रधराय नमः। ॐ चित्रध्वजपताकाय नमः। ॐ घोराय नमः। ॐ चित्ररथाय नमः। ॐ शिखिने नमः। ॐ कुलत्थभक्षकाय नमः। ॐ वैडूर्याभरणाय नमः। ॐ उत्पातजनकाय नमः। ॐ शुक्रमित्राय नमः। ॐ मन्दसखाय नमः। ॐ शिखिनेन्दपकाय नमः। ॐ अन्तर्वेदिने नमः। ॐ ईश्वराय नमः। ॐ जैमिनो गोत्रजाय नमः। ॐ चित्रगुप्तात्मने नमः। ॐ दक्षिणामुखाय नमः। ॐ मुकुन्दवरपात्राय नमः। ॐ महासुरकुलोद्भवाय नमः। ॐ घनवर्णाय नमः। ॐ लघुदेहाय नमः। ॐ मृत्युपुत्राय नमः। ॐ उत्पातरूपधारिणे नमः। ॐ अदृश्याय नमः। ॐ कालाग्निसन्निभाय नमः। ॐ नृपीठाय नमः। ॐ ग्रहकारिणे नमः। ॐ सर्वोपद्रवकारकाय नमः। ॐ चित्रप्रसूताय नमः। ॐ अवलाय नमः। ॐ सर्वव्याधिविनाशकाय नमः। ॐ अपसव्यप्तचारिणे नमः। ॐ नवमे पापदायकाय नमः। ॐ पञ्चमे शोकदाय नमः। ॐ उपरागगोचराय नमः। ॐ पूरुषकर्मणे नमः। ॐ तुरीये सुखप्रदाय नमः। ॐ तृतीये वैरदाय नमः। ॐ पापग्रहाय नमः। ॐ स्फोटकारकाय नमः। ॐ प्राणनाथाय नमः। ॐ पञ्चमे श्रमकारकाय नमः। ॐ द्वितीयस्फुटवाग्धात्रे नमः। ॐ विषाकुलितवस्त्राय नमः। ॐ कामरूपिणे नमः। ॐ सिंहदन्ताय नमः। ॐ सत्योपनृतवते नमः। ॐ चतुर्थे मातृनाशाय नमः। ॐ नवमे पितृनाशाय नमः। ॐ अन्त्यैवैरप्रदाय नमः। ॐ सुतानन्दबन्धवक्राय नमः। ॐ सर्पाक्षिचाताय नमः। ॐ अनङ्गाय नमः। ॐ कर्मराशुद्भवाय नमः। ॐ अपान्तकीर्तिदाय नमः। ॐ सप्तमे कलहप्रदाय नमः। ॐ अष्टमे व्याधिकर्त्रे नमः। ॐ धने बहुसुखप्रदाय नमः। ॐ जनने रोगदाय नमः। ॐ अध्वरिमूर्धजाय नमः। ॐ ग्रहनायकाय नमः। ॐ पापदृष्टये नमः। ॐ खेचराय नमः। ॐ शाम्भवाय नमः। ॐ अशेषपूजिताय नमः। ॐ शाश्वताय नमः। ॐ वटाय नमः। ॐ शुभाशुभफलप्रदाय नमः। ॐ धूम्राय नमः। ॐ सुधापायिने नमः। ॐ अजिताय नमः। ॐ भक्तवत्सलाय नमः। ॐ सिंहासनाय नमः। ॐ केतुमूर्तये नमः। ॐ रवीन्दुद्युतिनाशकाय नमः। ॐ अमराय नमः। ॐ पीठकाय नमः। ॐ अमराय नमः। ॐ विष्णुदृष्टाय नमः। ॐ अमरेश्वराय नमः। ॐ भक्तरक्षकाय नमः। ॐ वैचित्रकपोलस्यन्दनाय नमः। ॐ विचित्रफलदायिने नमः। ॐ भक्ताभीष्टफलप्रदाय नमः। फलासपुष्पसङ्कासे तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। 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 फलासपुष्पसङ्कासं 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 तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। हलासपुष्पसङ्कासं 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 तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। फलासपुष्पसङ्कासं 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 तारकाग्रहमस्तकं रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। नमः सूर्याय चन्द्राय मङ्गलाय बुधाय च गुरुः शुक्रः शनिभ्यश्च राहवे केतवे मङ्गलम्। मङ्गलं शुभमङ्गलम् मङ्गलं जयमङ्गलम् मङ्गलं नित्यमङ्गलम्। കേരളത്തിലെമ്പാടുമുള്ള ഓഡിയോ വീഡിയോ CD ഉപഭോക്താക്കൾക്ക് ഒരു സന്തോഷ വാർത്ത. ഓഡിയോ സിഡികളുടെയും വീഡിയോ സിഡികളുടെയും വിപുല ശേഖരവുമായി horizon audio and video super മാർക്കറ്റിന്റെ പുതിയ ഹോൾസെയിൽ ഷോറൂം MG റോഡിൽ തുറന്നു പ്രവർത്തനം ആരംഭിച്ചിരിക്കുന്നു. എല്ലാ പ്രമുഖ കമ്പനികളുടെയും മലയാളം, തമിഴ്, ഹിന്ദി, ഇംഗ്ലീഷ് സിനിമകൾ, ആനിമേഷൻ ഫിലിമുകൾ, കവിതാ സമാഹാരങ്ങൾ, സൂപ്പർ ഹിറ്റ് ഹാസ്യ പരിപാടികൾ, ബ്ലാങ്ക് സിഡികൾ, DVDകൾ, ഇതുമായി ബന്ധപ്പെട്ട അനുബന്ധ സമാഹാരങ്ങൾ എല്ലാം ഒരേ കുടക്കീഴിൽ horizon audio and video super market. പഴയതും പുതിയതുമായ വിവിധ ഭാഷകളിലുള്ള സിനിമകളുടെയും ഗാനങ്ങളുടെയും സിഡികൾ ഹൊറിസോണിൽ നിന്നും യഥേഷ്ടം തിരഞ്ഞെടുക്കാം. എല്ലാ കമ്പനികളുടെയും DVD, audio CD, video CD, MP3, computer games, CD player, home theatre എന്നിവ പർച്ചേസ് ചെയ്യുമ്പോൾ മറ്റാർക്കും നൽകാനാവാത്ത വിധം 10% വരെ ഡിസ്കൗണ്ട് നൽകുന്നു. Horizon audio and video super market. നിങ്ങൾ എവിടെ തേടി നടന്നാലും ലഭ്യമാവാത്ത സിനിമകളുടെയും ഗാനങ്ങളുടെയും അത്യപൂർവ ശേഖരം എറണാകുളം MG റോഡിലെ horizon audio and video super മാർക്കറ്റിൽ മാത്രം. കൂടുതൽ വിവരങ്ങൾക്ക് ഹെൽപ്പ് ലൈൻ നമ്പറുമായി ബന്ധപ്പെടുക. 0484 402 1473. Horizon audio and video super market, Safa complex, TD east Sannidhi, beside metro Mafatlal, MG road, Ernakulam, Cochin 35. Phone 0484 402 1473.